श्री पंचमुखी हनुमान कवचम् विनियोगः। ॐ अस्य श्री पंचमुख हनुमन्मन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, श्री पंचमुख विराट हनुमान देवता, ह्रीं बीजं, श्रीं शक्तिः, क्रौं कीलकं, क्रूं कवचं, क्रैं अस्त्राय फट्। मम सकल कार्यार्थ सिद्ध्यर्थे जपे विनियोगः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि, शृणु सर्वाङ्गी सुन्दरं यत्कृतं देवदेवेशि ध्यानं हनुमतः प्रियं। पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भृकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषा भीषणं भयनाशनं। पश्चिमे गारुडं वक्त्रं वक्रतुण्डमहाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरसौकरवक्त्रं च कृष्णदीप्तभूमपं पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरं। दुर्गते शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलुं। भिन्दिपालं ज्ञानमुद्रां दशर्वीमुनिपुङ्गवा एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखं। पञ्चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं सशङ्खविभूतं कपिराजवीर्यं। पीताम्बरादिमुकुटैरपि शोभिताङ्गं पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं शत्रुसंहर मां रक्ष श्रियैदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्रीपञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिर्नुष्टुप्छन्दः, श्रीसीतारामचन्द्रो देवता, हनुमानति बीजं, वायुदेवता इति शक्तिः। श्रीरामचन्द्रावरप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ हं हनुमान अङ्गुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अञ्जनीसुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रुं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्य प्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासह रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते पर्यन्त्रतन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखे गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पञ्चमुखी हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्या प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अंतरिक्षग्रह पर्यंत्र परमंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पंचमुखी हनुमद्वर प्रसादक सर्वरक्षकाय जम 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः। एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं। द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं। त्रिवारं पठेत् नित्यं सर्वसम्पत्करं परं। चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरं। पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं। षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं। सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम्। अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं। नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं। दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। विनियोगः। ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, श्रीपञ्चमुखविराट् हनुमान देवता, ह्रीं बीजं, श्रीं शक्तिः, क्रौं कीलकं, क्रूं कवचं, क्रैं अस्त्राय फट्। मम सकलकार्यार्थसिद्ध्यर्थे जपे विनियोगः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गी सुन्दरं। यत्कृतं देवदेवेशि ध्यानं हनुमतः प्रियं। पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भृकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजो वपुषा भीषणं भयनाशनं। पश्चिमे गारुडं वक्त्रं वक्रतुण्डमहाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरसौकरवक्त्रं च कृष्णदीप्तभूमपं पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं। येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरं। दुर्गते शरणं तस्य सर्वशत्रुहरं परं। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं। मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलुं। भिन्दिपालं ज्ञानमुद्रां दशर्वीमुनिपुङ्गवा। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखं। पञ्चास्यमच्युतमनेकविचित्रवर्णं। वक्त्रं सशङ्खविभूतं कपिराजवीर्यं। पीताम्बरादिमुकुटैरपि शोभिताङ्गं। पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं। शत्रुसंहर मां रक्ष श्रियैदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय। नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्रीपञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिर्नुष्टुप्छन्दः श्रीसीतारामचन्द्रो देवता हनुमानति बीजं वायुदेवता इति शक्तिः। श्रीरामचन्द्रावरप्रसादसिद्ध्यर्थे जपे विनियोगः करन्यासः। ॐ हं हनुमान अङ्गुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अञ्जनीसुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रुं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्य प्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासह रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते पर्यन्त्रतन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखे गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पञ्चमुखी हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्या प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह पर्यन्त्र परमन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादक सर्वरक्षकाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठेत् नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। विनियोगः। ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीपञ्चमुखविराट् हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रैं अस्त्राय फट् मम सकलकार्यार्थसिद्ध्यर्थे जपे विनियोगः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गी सुन्दरं यत्कृतं देवदेवेशि ध्यानं हनुमतः प्रियं पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भृकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषा भीषणं भयनाशनं पश्चिमे गारुडं वक्त्रं वक्रतुण्डमहाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरसौकरवक्त्रं च कृष्णदीप्तभूमपं पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरं दुर्गते शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलुं भिन्दिपालं ज्ञानमुद्रां दशर्वीमुनिपुङ्गवा एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं सशङ्खविभूतं कपिराजवीर्यं पीताम्बरादिमुकुटैरपि शोभिताङ्गं पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं शत्रुसंहर मां रक्ष श्रियैदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्रीपञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिर्नुष्टुप्छन्दः श्रीसीतारामचन्द्रो देवता हनुमानतिबीजं वायुदेवता इति शक्तिः। श्रीरामचन्द्रावरप्रसादसिद्ध्यर्थे जपे विनियोगः करन्यासः। ॐ हं हनुमान अङ्गुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अञ्जनीसुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रुं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्य प्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासह रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते पर्यन्त्रतन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखी पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखी गरुडासनाय पंचमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखी आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पंचमुखी हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्या प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अंतरिक्षग्रह पर्यंत्र परमंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पंचमुखी हनुमद्वरप्रसादक सर्वरक्षकाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठेत् नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। विनियोगः। ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीपञ्चमुखविराट् हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रैं अस्त्राय फट् मम सकलकार्यार्थसिद्ध्यर्थे जपे विनियोगः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गी सुन्दरं यत्कृतं देवदेवेशि ध्यानं हनुमतः प्रियं पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भृकुटिकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषा भीषणं भयनाशनं पश्चिमे गारुडं वक्त्रं वक्रतुण्डमहाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम् उत्तरसौकरवक्त्रं च कृष्णदीप्तभूमपं। पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं। येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरं। दुर्गते शरणं तस्य सर्वशत्रुहरं परं। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं। मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलुं। भिन्दिपालं ज्ञानमुद्रां दशर्वीमुनिपुङ्गव। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखं। पञ्चास्यमच्युतमनेकविचित्रवर्णं। वक्त्रं सशङ्खविभूतं कपिराजवीर्यं। पीताम्बरादिमुकुटैरपि शोभिताङ्गं। पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं। शत्रुसंहर मां रक्ष श्रियैदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्रीपञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिर्नुष्टुप्छन्दः श्रीसीतारामचन्द्रो देवता हनुमानति बीजं वायुदेवता इति शक्तिः। श्रीरामचन्द्रावरप्रसादसिद्ध्यर्थे जपे विनियोगः करन्यासः। ॐ हं हनुमान अङ्गुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अञ्जनीसुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रुं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्य प्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय। सीतासह रामचन्द्रवरप्रसादाय। षट्प्रयोगागम पञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते पर्यन्त्रतन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखे गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पञ्चमुखी हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्या प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह पर्यन्त्र परमन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादक सर्वरक्षकाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठेत् नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। विनियोगः। ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्रीपञ्चमुखविराट् हनुमान देवता ह्रीं बीजं श्रीं शक्तिः क्रौं कीलकं क्रूं कवचं क्रैं अस्त्राय फट् मम सकलकार्यार्थसिद्ध्यर्थे जपे विनियोगः। ईश्वर उवाच। अथ ध्यानं प्रवक्ष्यामि। शृणु सर्वाङ्गी सुन्दरं यत्कृतं देवदेवेशि ध्यानं हनुमतः प्रियं। पञ्चवक्त्रमहाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदं। पूर्वं तु वानरवक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भृकुटिकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुषा भीषणं भयनाशनं। पश्चिमे गारुडं वक्त्रं वक्रतुण्डमहाबलं सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरसौकरवक्त्रं च कृष्णदीप्तभूमपं पाताले सिंहं बेतालं ज्वररोगादिकृन्ततम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र ताटकाख्यं महासुरं। दुर्गते शरणं तस्य सर्वशत्रुहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिं। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतं मुष्टौ तु कोमोदकौ वृक्षं धारयन्तं कमण्डलुं। भिन्दिपालं ज्ञानमुद्रां दशर्वीमुनिपुङ्गवा एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभूषणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं। सर्वैश्वर्यमयं देवं हनुमद्विश्वतोमुखं। पञ्चास्यमच्युतमनेकविचित्रवर्णं वक्त्रं सशङ्खविभूतं कपिराजवीर्यं। पीताम्बरादिमुकुटैरपि शोभिताङ्गं पिङ्गाक्षमञ्चनिसुतं ह्यनिशं स्मरामि। मर्कटस्य महोत्साहं सर्वशोकविनाशनं शत्रुसंहर मां रक्ष श्रियैदापयं हरिम्। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रेतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशीकरणाय स्वाहा। ॐ अस्य श्रीपञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिर्नुष्टुप्छन्दः श्रीसीतारामचन्द्रो देवता हनुमानतिबीजं वायुदेवता इति शक्तिः। श्रीरामचन्द्रावरप्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ हं हनुमान अङ्गुष्ठाभ्यां नमः। ॐ वं वायुदेवता तर्जनीभ्यां नमः। ॐ अं अञ्जनीसुताय मध्यमाभ्यां नमः। ॐ रं रामदूताय अनामिकाभ्यां नमः। ॐ हं हनुमते कनिष्ठिकाभ्यां नमः। ॐ रुं रुद्रमूर्तये करतलकरपृष्ठाभ्यां नमः। हृदयादिन्यासः। ॐ हं हृदयाय नमः। ॐ वं शिरसे स्वाहा। ॐ अं शिखायै वषट्। ॐ रं कवचाय हुं। ॐ हं नेत्रत्रयाय वषट्। ॐ रुं अस्त्राय फट्। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्य प्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासह रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ ह्रीं हरिमर्कटमर्कटाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय वं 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 फट् स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय फं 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 स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ ह्रीं हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते पर्यन्त्रतन्त्रोच्चाटनाय स्वाहा। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखे पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखे गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये पञ्चमुखी हनुमते सकलजनवश्यकराय स्वाहा। ॐ अञ्जनीसुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्या प्रथमब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह पर्यन्त्र परमन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादक सर्वरक्षकाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं पठेन्नित्यं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं पठेत् नित्यं सर्वसम्पत्करं परं चतुर्वारं पठेन्नित्यं सर्वलोकवशीकरं पञ्चवारं पठेन्नित्यं सर्वरोगनिवारणं षड्वारं तु पठेन्नित्यं सर्वदेववशीकरं सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदम् अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकं। नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकं। दशवारं च पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। श्रीपञ्चमुखी हनुमत्कवचं श्रीहनुमतार्पणमस्तु। ॐ श्रीपञ्चमुखी हनुमद्देवाय नमः।